ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र लिङ्गानुशासनम् इत्याख्यं प्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् लिङ्गानुशासने अपि तत्र पुल्लिङ्गाधिकारः इति अवान्तरप्रकरणम् अस्माभिः पठ्यमानं वर्तते। तत्रापि अस्य पुल्लिङ्गाधिकारप्रकरणस्य च पुल्लिङ्गाधिकारप्रकरणाख्यस्य अवान्तरप्रकरणस्य तृतीयः च पाठः अस्माकं क्रमे प्रवृत्तः। तत्र सर्वादौ अस्माभिः यत् सूत्रं पठितं तत् णोपधः इति। णोपधः अकारान्तः पुंसि स्यात् पुल्लिङ्गे भवति इति सूत्रस्य अर्थः। गुणः गणः पाषाणः इति एतानि अत्र उदाहरणानि भवन्ति। ततः ऋण लवण पर्ण तोरण रणोष्णानि नपुंसके इति तत्र अग्रिमं सूत्रमिदं भवति। इदं पठितं तत्र ऋण इत्यादयः एते शब्दाः यद्यपि णोपधाः अकारान्ताः तथापि नपुंसकलिङ्गे एव भवन्ति। ततः कार्षापण स्वर्ण सुवर्ण व्रण चारण वृषण विषाण चूर्ण तीर्णानि नपुंसके च। कार्षापणादयः अत्र सूत्रे ये शब्दाः पठिताः ते पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति। तदनन्तरं सूत्रं पठितं थोपधाः थकारोपधाः शब्दाः पुल्लिङ्गे भवन्ति इति सूत्रस्य अर्थः रथः इति च उदाहरणं दृष्टं। ततः काष्ठपृष्ठसिक्थोक्तानि नपुंसके अयम् अपवादः पठितः। काष्ठादयः एते शब्दाः नपुंसकलिङ्गे भवन्ति इति अस्य अर्थः दृष्टः। ततः काष्ठादिगर्था स्त्रियाम् इति अग्रिमं सूत्रं पठितं। तत्र काष्ठादिगर्था या वर्तते स्त्रीलिङ्गे, नाम काष्ठशब्दः दिग्वाचकः स्त्रीलिङ्गे भवति। इमाः काष्ठाः इति उदाहरणं पठितं। ततः तीर्थप्रोथयूथगाथानि नपुंसके च एते शब्दाः तीर्थादयः पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति। ततः पुनः अग्रिमं सूत्रं पठितं नोपधः अदन्तः नकारान्तः शब्दाः पुल्लिङ्गे भवन्ति। इनः फेनः इति उदाहरणद्वयमत्र दृष्टं। ततः जघनाजिनतुहिन काननवन वृजिन विपिन वेतन शासन सोपान मिथुन श्मशान रत्न निम्न चिह्नानि नपुंसके इति अग्रिमं सूत्रं पठितम्। अत्र जघनादयः ये शब्दाः एते नपुंसकलिङ्गे भवन्ति नोपधाः सन्तः अपि। पूर्वस्य अपवादः इति उक्तमेव। तदनन्तरं मान यानाभिधान नलिन पुलिनोद्यान शयनासन स्थान चन्दनालान समान भवन वसन संभावन विभावन विमानानि नपुंसके च इति अग्रिमम् इदं सूत्रं पठितम्। अत्र मानादयः एते शब्दाः ये वर्तन्ते ते तत्र पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति। अयं मानः इदं मानम् इति इमानि अत्र उदाहरणानि भवन्ति। ततः अग्रिमं सूत्रम् अस्माभिः पठितं पोपधाः पकारोपधाः शब्दाः अदन्तभूताः पुल्लिङ्गे भवन्ति। यूपः दीपः सर्पः एतानि अत्र उदाहरणानि भवन्ति। ततः अपवादः पठितः पापरूपोडुप तल्पशिल्प पुष्पषष्प समीपान्तरीपाणि नपुंसके एतानि शब्द पाप इत्यादि शब्दस्वरूपाणि नपुंसकलिङ्गे भवन्ति
इदं पापम् इत्येव। ततः शूर्प कुतप कुणप द्वीप विटपानि नपुंसके च एतानि शब्दस्वरूपाणि पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति। अयं शूर्पः इदं शूर्पम् एवम् अत्र लिङ्गभेदः द्वयत्वं भवति इति। ततः अग्रिमः अधिकारः पठितः भोपदः। तत्र भकारोपधाः शब्दाः अकारान्तः पुल्लिङ्गे भवन्ति। स्तम्भः कुम्भः इति रूपद्वयं तत्र पठितं। ततः तत्र तलभन् नपुंसकम् इति अपवादः पठितः। तलभशब्दः भोपदः अस्ति यदि तर्हि अपि नपुंसकलिङ्गे एव भवति। ततः जृम्भन् नपुंसके च इति अग्रिमं सूत्रं पठितं। जृम्भशब्दः तत्र पुल्लिङ्गे अपि भवति, नपुंसकलिङ्गे अपि भवति। तदनन्तरं सूत्रं पठितं मोपधः। मकारोपधः अकारान्तः यः शब्दः सः तत्र पुल्लिङ्गे भवति इति सूत्रस्य अर्थः दृष्टः। सोमः भीमः इति उदाहरणद्वयमत्र साधितम्। अस्य अपवादः दृष्टः। रुक्मसिद्ध्मयुग्मेध्मगुल्माध्यात्मकुङ्कुमानि नपुंसके। रुक्मादयः एते शब्दाः तत्र नपुंसकलिङ्गे एव भवन्ति, मोपधः सन्ति यदि तर्हि अपि। ततः सङ्ग्रामदाडिमकुसुमाश्रमक्षेमक्षौममोहोद्दामानि नपुंसके च। सङ्ग्रामादयः एते शब्दाः तत्र नाम पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति। अयं सङ्ग्रामः, इदं सङ्ग्रामम्, इमानि अत्र उदाहरणानि भवन्ति। ततः सूत्रं पठितं योपधः। यकारोपधः यः शब्दः वर्तते अकारान्तश्च सः पुल्लिङ्गे भवति। समयः हयः इति। अस्य अपवादः अग्रे पठितः। किसलय हृदय इन्द्रियोत्तरीयाणि नपुंसके। हृदय इत्यादीनि शब्दस्वरूपाणि इमानि नपुंसकलिङ्गे भवन्ति इति। ततः गोमय कषाय मलयान्वयाव्ययानि नपुंसके च इति अग्रिमं सूत्रं पठितं। गोमय इत्यादीनि शब्दस्वरूपाणि पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति इति अर्थः। ततः एतावन्ति सूत्राणि अस्माभिः गते पाठे पठितानि। अपि च तत्र गतपाठे अस्माभिः अत्र भैरवीचन्द्रकलाव्याख्यायाः या कापि पङ्क्तिः न पठिता वर्तते, यतः व्याख्यायाम् एतावतः प्रवृत्तस्य पाठस्य विषये व्याख्यायां किमपि नोक्तं वर्तते, अतः भवतु नाम। यतः अग्रे व्याख्यायाः प्रसङ्गः आरब्धः भविष्यति अथवा व्याख्या यत्र मूलेन सह सम्मिलिता भविष्यति, वयं ततः अग्रे पुनः अग्रे पठिष्यामः। अयं पञ्चमः पाठः लिङ्गानुशासनस्य, किञ्च अवान्तरप्रकरणस्य तत्र पुंलिङ्गाधिकारस्य तृतीयः च पाठः सम्पन्नः। अधुना तत्र अस्य लिङ्गानुशासनप्रकरणस्यास्य तत्र अस्माकं क्रमे षष्ठः पाठः आरब्धः भवति। पुल्लिङ्गाधिकारस्य तु चतुर्थः एषः पाठः आरब्धः भवति। नाम आहत्य लिङ्गानुशासनस्य षष्ठः, लिङ्गानुशासने अवान्तरप्रकरणस्य तत्र पुल्लिङ्गाधिकाराख्यस्य प्रकरणस्य तु चतुर्थः एषः पाठः भवति इति भावः। सम्यक्। अग्रिमं सूत्रं वयम् अधुना पठामः। मूले पश्यामश्चेत् तत्र सूत्रं भवति अग्रे रोपधः। रः उपधा यस्य सः रोपधः बहुव्रीहिः इत्याख्यः समासः अत्र भवति। ततश्च पुमान् लिङ्गम् इति अधिकारद्वयमत्र अनुवर्तते। प्राग्रश्मेरकारान्तः इत्यस्मात् सूत्रात् अकारान्तः इति अनुवर्तते। सूत्रार्थः स्पष्टः एव अस्ति,
नाम रोपदः यः शब्दः अकारान्तः सः पुल्लिङ्गे भवति इति। क्षुरः अङ्कुरः इति उदाहरणद्वयं प्रदत्तं दृश्यते। तत्र क्षुर इति टुक्षुशब्दे इति धातोः ऋजेन्द्राग्र इति उणादिसूत्रात् रन् प्रत्यये सति सिद्ध्यति। अङ्कुर इति शब्दः अकिलक्षणे इति धातोः तस्य इदित्वान्नं भवति। मन्दिवास् इत्यादि उणादिसूत्रद्वारा उर्च प्रत्ययकृते सति अङ्कुर इति शब्दः सिद्धः भवति। समीचीनम्। अस्य अपवादः अधुना अग्रे पठ्यते। सूत्रं पठामः, ततः परं तस्य अर्थम् अपि च तत्र विद्यमानं क्रमशः एकैकमपि उदाहरणं पश्यामः। यद्यपि तस्य शब्दानां पठनमेव उदाहरणम् अथवा सूत्रपठनमेव उदाहरणं, यथा सूत्रे एव सर्वत्र उदाहरणानि सन्ति। द्वाराग्रस्फारतक्रवक्रवप्रक्षिप्रक्षुद्रनीरतीरदूरकृच्छ्ररन्ध्राश्वभ्रभीरगभीरक्रूरविचित्र केयूरकेदारोदराजस्रशरीरकन्दरमन्दारपञ्जराजरजठर जठराजिर वैरचामरपुष्करगह्वरकुटीरकुलीरचत्वरकाश्मीरनीराम्बरशिशिरतन्त्रयन्त्रनक्षत्रक्षेत्रमित्रकलत्रचित्रमूत्रसूत्र वक्त्रनेत्रगोत्र अङ्गुलित्रभलत्रशस्त्रशास्त्रवस्त्रपत्रपात्रछत्राणि पत्रपात्रछत्राणि नपुंसके इति एवम् इदं सूत्रं भवति। द्वारादीनां प्रकृते इतरेतरयोगद्वन्द्वः भवति। प्रथमं पदं प्रथमाविभक्तेः बहुवचनान्तं भवति। किञ्च अत्र नाम नपुंसके इति सप्तमी विभक्तेः एकवचनान्तं भवति। गतसूत्रस्य अपवादः भवति। इदं द्वारम् इत्यादि आदिना तत्र अन्येपि सर्वेपि एते शब्दाः अत्र द्रष्टव्याः। सम्यक्। एवं तर्हि द्रुवर्णे इति धातोः नाम णिच् प्रत्ययः भवति स्वार्थिकः, ततः पचाद्यचिसति द्वारशब्दः सिद्धः भवति। अग्रे तत्र अस्माभिः उणादिषु सूत्रं पठितं खलु, स्फायि तञ्चि वञ्चि इत्यादि। तत्सूत्रस्य ये शब्दाः तेन सूत्रेण साध्यन्ते ते शब्दाः अत्र प्रायशः उदाहरणत्वेन भवन्ति। अग्रे अस्ति अग्र। अगकुटिलायां गतौ इत्यतः ऋजेन्द्राग्र इति सूत्रद्वारा रन् प्रत्यये अग्रशब्दः सिद्धः भवति। ओस्फायि वृद्धौ इत्यतः रक् प्रत्यये सति स्फारशब्दः सिद्धः भवति। तञ्चुगतौ इत्यतः रक् प्रत्यये सति तक्र इति शब्दः सिद्धः भवति। वञ्चुगतौ इत्यतः रक् प्रत्यये सति वक्रशब्दः सिद्धः भवति नकारलोपादिकं कृत्वा। डुवप बीजसन्ताने इत्यतः रन् प्रत्यये सति वप्रशब्दः सिद्धः भवति। क्षिपप्रेरणे इति धातोः रक् प्रत्यये सति क्षिप्रशब्दः सिद्धः भवति। ततश्च क्षुदिरसम्प्रेषणे इति धातोः नाम क्षुधधातोः रक् प्रत्यये सति क्षुद्रशब्दः सिद्धः भवति। णीयप्रापणे इति धातोः रक् प्रत्यये सति नीरशब्दः सिद्धः भवति। तीरकर्मसमाप्तौ इति धातोः पचाद्यचिसति तीरशब्दः सिद्धः भवति। दूरपूर्वकात् इणधातोः दूरीणो लोपश्चेति रक् प्रत्यये सति धातोः लोपे च सति दूरशब्दः सिद्धः भवति। कृतिछेदने इति धातोः कृतेश्छः क्रूचा इत्यनेन रक् प्रत्यये सति कृच्छ्रशब्दः सिद्धः भवति। छत्वमपि भवति अत्र औणादिकेन सूत्रेण। रथहिंसा संराध्योः इति सूत्रेण बाहुलकात् रकि सति रन्ध्रशब्दः सिद्धः भवति। ततश्च अशभोजन इति धातोः रक् प्रत्यये सति अर्षशब्दः सिद्धः भवति रुधिरार्थे रक्तार्थे च। ततः श्वभ्रगतौ इति धातोः पचाद्यचि सति श्वभ्रशब्दः सिद्धः भवति। निभीभय इति धातोः रक् प्रत्यये सति भीरशब्दः सिद्धः भवति। गम्लुगतौ इति धातोः
इरन् प्रत्यये सति गभीरगम्भीरौ इति एतेन निपात्यते। ईरन् प्रत्ययान्ततया गभीरशब्दः सिद्धः भवति। ततश्च कृतिछेदने धातोः कृतेश्चः क्रू च इत्यनेन रक् प्रत्यये सति क्रू इति आदेशे च सति क्रूरशब्दः सिद्धः भवति। ततः विपूर्वकात् चीयचयने इति धातोः अमि चीमि इत्यादि औणादिसूत्रद्वारा क्त्र प्रत्यये सति विचित्रशब्दः सिद्धः भवति। ततः केयुर् इति शब्दे विग्रहः भवति। के यौति, के नाम बाहुशिरः अत्र विवक्षितं भवति। बाहुशिरसि यौति इति युमिश्रणयोः इति धातोः खर्जपिञ्जादिभ्यश्च ऊरोलचौ इति सूत्रद्वारा औणादिकेन सूत्रेण ऊर् इति प्रत्ययः अत्र विहितः भवति। केयूर् इति शब्दः सिद्धः भवति। ततः के जले शिरसि वा दारो यस्य, तत्र सप्तम्याः अलुक् भवति। अपि च केदार इति शब्दः सिद्धः भवति। समीचीनं। ततः दार इति च शब्दः दृविदारणे धातोः गञ् प्रत्ययकृते सिद्धः भवति। एवम् आहत्य समासं कृत्वा केदार नाम उपपदसमासं विधाय केदार इति शब्दः सिद्धः भवति। ततः उत्पूर्वकात् दृ धातोः उदिदृणाते रजरौ इत्यादि गुणादिसूत्रद्वारा अच् प्रत्यये सति उदरम् इति शब्दः सिद्धः भवति। ततः नञपूर्वकात् जसुमोक्षण इति धातोः नमिकम्पिस्म्य जसगमहिंसति पौरः इति अष्टाध्यायीसूत्रद्वारा रप्रत्यये सति अजस्रशब्दः सिद्धः भवति। ततः श्रुहिंसायाम् इति धातोः कृ शु पृ कटिपटि शोटिभ्यः ईरन् इत्यतः ईरन् इति प्रत्यये सति तत्र शरीरशब्दः सिद्धः भवति। कन्दर इत्यत्र तत्र ऋच्छेररः नाम प्रत्ययान्तत्वात् बाहुलकात् कन्दर इति शब्दः अपि सिद्धः भवति। धातुः तु तत्र द्रष्टव्यः, बाहुलकादेव तत्र प्रकृतिरूपं ग्राह्यम् अथवा धात्वन्तरं किञ्चन अस्ति यत्र नुमागमः भवेत् तादृशमपि स्वीकर्तुं शक्यते। मन्दार इति मदिस्तुत्यादि अर्थे यः धातुः वर्तते मन्द इति, ततः मन्दिभ्य आरन् इत्यतः आरन् प्रत्यये सति मन्दार इति शब्दः सिद्धः भवति। ततः पिजि सम्पर्के इति धातोः बाहुलकात् अरप्रत्यये सति पञ्जर इति शब्दः सिद्धः भवति। ततः जरा अजरम् इति अविद्यमाना जरा यस्य तत् अजरम् इति शब्दः सिद्धः भवति। एवं विग्रहे सति जर इति तु जृ-वयोहानौ इत्यनेन सिद्ध्यति। ततः जायते यत्र जन्तुः मलः वा इति विग्रहे जनिप्रादुर्भावित धातोः जनेररष्ठ च इति औणादिकसूत्रेण अरप्रत्यये सति जठर इति शब्दः सिद्धः भवति। अजगतौ इति धातोः अजिरशिशिर इत्यादि सूत्रद्वारा किरच इति प्रत्यये सति अजिर इति शब्दः सिद्धः भवति। ततः वीर इति शब्दात् वीरस्य कर्म इति अर्थे द्वन्द्वाद्वन्द्वैरमैथुनिकयोः इति सूत्रद्वारा वैर शब्दस्य निर्देशत्वात् अणप्रत्ययान्तत्वात् तत्र आदिवृद्ध्यादिकं कृत्वा वैर इति शब्दः सिद्धः भवति। मूलतः अत्र वीर इति धातुः एव भवति, तस्मात् अच् प्रत्ययः अथवा गञ् प्रत्यये सति वीरशब्दः सिद्धः भवति। ततः अणप्रत्यये सति तद्धिते वैर इति शब्दः सिद्धः भवति। सम्यक्। चमु अदने इति अस्मात् सूत्रात् अर्तिकमिभ्रम इत्यादि सूत्रद्वारा अर इति प्रत्यये सति चामर इति शब्दः सिद्धः भवति। ततः स्वार्थिके अणि सति चमर इति शब्दः सिद्धः भवति, तस्मात् स्वार्थिके अणि सति चामर इति शब्दः अपि सिद्धः भवति। ततः पुष्कर पुष्टौ इति धातोः पुषः कित् इत्यनेन करन् इति प्रत्यये सति पुष्करशब्दः सिद्धः भवति। ततः गाहु विलोडने इति धातोः छित्वर छत्वर इत्यादि सूत्रद्वारा श्वरच प्रत्ययान्ततया गह्वरशब्दः निपातितः भवति। ततः कुहर इत्यत्र कुंहरति इति व्युत्पत्तौ हरतेरनुद्यमने च इति कु इति उपपदे सति तत्र अच प्रत्ययान्तः कुहर इति शब्दः सिद्धः भवति। कुटीर
कृषु पृकटि इत्यादि सूत्रद्वारा बाहुलकात् तत्र ईरन् इति प्रत्ययः सिद्धः भवति, कुटीर इति शब्दः सिद्धः भवति। कुलीरं कुलसंस्थाने इति धातोः ईरन् इति प्रत्ययः सति कुलीर इति शब्दः सिद्धः भवति। ततः चत्वरं चते याचने इति धातोः कृगृषुरुञ्चतिभ्यः श्वरच् इति सूत्रद्वारा श्वरच् प्रत्ययः सति चत्वर इति शब्दः सिद्धः भवति। ततश्च काश्मीर इति कश्मीरे भवम् इत्यर्थे, नाम कश्मीर शब्दः तत्र भव इत्यर्थे सति अणि सति काश्मीर इति शब्दः सिद्धः भवति। कश्मीर इत्यत्र तु कषधातोः कषेर्मुट्च इति सूत्रद्वारा ईरन् प्रत्ययः मुडागमः च यदा क्रियते तदा कश्मीर इति शब्दः सिद्धः भवति सूत्रद्वारा। णीयप्रापणे इति धातोः स्फायितञ्च इत्यादिना रक् प्रत्ययः सति नीर् शब्दः सिद्धः भवति। अभिशब्दे इति धातोः घञ् प्रत्ययः सति अम्बरशब्दः सिद्धः भवति। धातोः इदित्वा नुं भवति, नैव अम्बशब्दः सिद्धः भवति। ततः अं शब्दं रात् इति रादान इति धातोः आतोनुपसर्गे कः इत्यनेन प्रत्ययः सति आतोरोपिटिस् इत्यादिकं कृत्वा तत्र अम्बर इति शब्दः सिद्धः भवति। ततः शशप्लुतगतौ इति धातोः अजिर शिशिर इत्यादि सूत्रद्वारा किर्च प्रत्ययः सति शिशिर इति शब्दः सिद्धः भवति। ततः तनुविस्तार इति धातोः सर्वधातुभ्यः ष्ट्रन् इत्यतः ष्ट्रन् प्रत्ययः सति तन्त्र इति शब्दः सिद्धः भवति। यम उपरम इति धातोः गृधुवीपच इत्यादि सूत्रद्वारा त्र प्रत्ययः सति यन्त्र इति शब्दः सिद्धः भवति। ततः न क्षदते इति अर्थे क्षद नाम नैपूर्वकात् क्षदधातोः गृध्रुवी इत्यादि सूत्रद्वारा त्र प्रत्ययः सति तत्र नभ्राण्णपान्न इति सूत्रद्वारा नयः प्रकृतिभावे च सति नक्षत्रशब्दः सिद्धः भवति। ततः क्षि निवासगत्योः इति धातोः सर्वधातुभ्यः ष्ट्रन् इति ष्ट्रन् प्रत्ययः सति क्षेत्रशब्दः सिद्धः भवति। ततः निमिदा स्नेहने इति मिदधातोः अमिचमि शशिभ्यः क्रः इति सूत्रद्वारा क्त्र प्रत्ययः सति मित्र इति शब्दः सिद्धः भवति। ततः कलत्र इत्यत्र गड सेचने इति धातोः गडे रादेश्चकः इति सूत्रद्वारा अत्र प्रत्ययः सति अत्र इति प्रत्ययः सति कलत्र इति शब्दः सिद्धः भवति। ततश्च तत्र चीनचयने इति धातोः अमीचि इत्यादि सूत्रद्वारा क्त्र प्रत्ययः सति चित्र इति शब्दः सिद्धः भवति। ततः मूत्रप्रस्रवणे इति धातोः मूत्र इति शब्दात् तत्र घञ् प्रत्ययः सति मूत्रशब्दः सिद्धः भवति। सूत्रवेष्टने इति धातोः तत्र पचाद्यचि सति सूत्र इति शब्दः सिद्धः भवति। वक्त्र इत्यत्र वचपरिभाषणे धातोः गृधिपीपच इत्यादि सूत्रद्वारा अत्र प्रत्ययः सति वक्त्रशब्दः सिद्धः भवति। नेत्र इत्यत्र णीयप्रापणे इति धातोः दाम्नि शस युयुज् इति सूत्रद्वारा अत्र प्रत्ययः सति नेत्र इति शब्दः सिद्धः भवति। ततः गोत्र इति तु पृथ्वीं त्रायते इत्यर्थे तत्र गाम् अर्थात् पृथ्वीं त्रायते इत्यर्थे गो शब्दपूर्वकत्वात् त्रयीपारनिर्धातोः आतोनुपसर्गे कः इत्यनेन प्रत्ययः सति आतो लोपिटि च इत्यादिकं कृत्वा गोत्रशब्दः सिद्धः भवति। ततः अङ्गुलित्र इत्यत्र त्रयीं पारनिति धातोः आतोनुपसर्गे कः इति प्रत्ययः सति तत्र अङ्गुलित्र इति शब्दः सिद्धः भवति। ततः भलपरिभाषणहिंसादानेषु इति धातोः बाहुलकात् अत्र प्रत्ययः सति भलत्र शब्दः सिद्धः भवति। ततः शसुहिंसायाम् इति धातोः दाम्नि शसु युयुज् स्तुतुत् इत्यादि अष्टाध्यायीसूत्रद्वारा ष्ट्रन् प्रत्ययः सति शस्त्र इति शब्दः सिद्धः भवति। ततः शास्त्र इत्यत्र शासु अनुशिष्टो इति धातोः सर्वधातुभ्यः ष्ट्रन् इत्यनेन ष्ट्रन् प्रत्ययः सति शास्त्रशब्दः सिद्धः भवति। ततः वस्त्र इत्यत्र वस आच्छादने इति धातोः सर्वधातुभ्यः ष्ट्रन् इत्यतः ष्ट्रन् प्रत्ययः सति वस्त्र इति शब्दः सिद्धः भवति। पत्र इत्यत्र पतलगतौ इति धातोः सर्वधातुभ्यः ष्ट्रन् इति ष्ट्रन् प्रत्ययः सति पत्रशब्दः सिद्धः भवति। पात्र इत्यत्र पापाने इति धातोः सर्वधातुभ्यः ष्ट्रन् इत्यनेन ष्ट्रन् प्रत्ययः सति पात्रशब्दः सिद्धः भवति।
अन्तिमश्च छत्र इति शब्दः छद अपवारण इति धातोः तत्र सर्वधातुभ्यः ष्टर्न् इति सूत्रद्वारा ष्टर्नि सति तत्र इस्मन्त्रन् क्विषुज इत्यनेन धातोः ह्रस्वत्वमपि भवति, छत्रशब्दः अत्र सिद्धः भवति। एवञ्च सामान्येन अत्र अस्माभिः नाम अतिसूक्ष्मतया न, परन्तु केवलं प्रकृतिप्रत्ययपरिचयपूर्वकतया सर्वेषामपि शब्दानाम् अत्र प्रकृतिप्रत्ययविभागः चिन्तितः। सर्वेषामपि एतेषां शब्दानां द्वाराग्रेति सूत्रद्वारा तत्र नपुंसकलिङ्गता भवति। सर्वे शब्दाः एते रोपधाः सन्ति यदि तर्हि अपि रोपधः इत्यनेन पुल्लिङ्गतां नार्हन्ति, अपवादः अत्र वर्तते, नपुंसकलिङ्गे एते भवन्ति इति भावः। समीचीनं। ततः अग्रिमं सूत्रमधुना पठामः। शुक्रमदेवतायाम् इति भवति अग्रिमं सूत्रं। तत्र शुक्रम् इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। अदेवतायां, न देवता अदेवता, तस्याम् अदेवतायां नपुंसके लिङ्गम् इति अनुवर्तते। नपुंसक इति गतसूत्रादेव अनुवर्तते, रोपधः इत्यनुवर्तते। प्राग्रश्मेरकारान्तः इत्यतः अकारान्तः इति च अनुवर्तते। ततश्च सूत्रस्य अर्थः भवति, नाम रोपधशब्दः शुक्र इति यः वर्तते अकारान्तः, सः देवताभिन्नार्थे यदा प्रयुज्यते तदा नपुंसकलिङ्गे भवति। इदं शुक्रं रेतः इति उच्यते। नाम वीर्यस्य विशेषणम् अथवा नेत्ररोगविशेषस्य विशेषणत्वेन इदं प्रयुज्यते। सम्यक्। ततः अग्रिमं सूत्रमधुना पठामः। मूले सूत्रं दृश्यते। आम्। चक्रवज्रान्धकारसारावारपारक्षीरतोमरशृङ्गारभृङ्गारमन्दार मन्दारोषीरतिमिर शिशिराणि नपुंसके च। चक्रादयः शब्दाः अत्र पठिताः। प्रथमं वचनं प्रथमं पदं प्रथमाविभक्तेः बहुवचनान्तम् अस्ति। नपुंसके इति सप्तमीविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। अत्र चकारात् पुंसि, नाम पुल्लिङ्गे अपि एते शब्दाः भवन्ति इत्युच्यते। ततः चक्रः चक्रम् इत्यादि इति मूले कथयति। एवं खलु। तत्र कृ इति धातोः षञर्थेकविधानमिति सूत्रेण कप्रत्यये सति पुनः तत्र द्विर्वचनप्रकरणे क्रियादिनां के इति भाष्यवचनद्वारा द्वित्वं भवति। अभ्यासकार्यादिकं कृत्वा च कृ अ गुणः तत्र एवं यण भवति। चक्र इति शब्दः सिद्धः भवति। वजगतौ इति धातोः ऋज्रेन्द्रागरिति उणादिसूत्रद्वारा रन् प्रत्यये सति वज्रशब्दः सिद्धः भवति। किञ्च अन्धदृष्ट्युपघात इति सूत्रद्वारा घञ् प्रत्यये सति अन्धशब्दः भवति। अन्धं करोति इति अर्थे कर्मण्यण् इति अण् प्रत्यये सति अन्धकार इति शब्दः सिद्धः भवति। ततश्च तत्र सार् इत्यत्र सृगतौ इति धातोः घञ् प्रत्यये सति सृस्थिरे इत्यनेन घञ् प्रत्यये सति सार् इति शब्दः सिद्धः भवति। ततः अवारः अवारम् अव इति उपसर्गपूर्वकत्वात् ऋगतौ इति धातोः घञ् सति अवारशब्दः सिद्धः भवति। ततः पारः पारं, तत्र पृपालनपूरणयोः इति धातोः घञ् इति प्रत्यये सति पारशब्दः सिद्धः भवति। क्षीर् इति क्षीनिवासगत्योः इति धातोः शुसिचिमीनाम् इति धातोः क्रन् प्रत्यये सति क्षीर् इति शब्दः सिद्धः भवति। ततः तत्र तो इति उपपदे सति, नाम तु धातोः विचि सति तो इति शब्दः सिद्धः भवति। तस्मिन् उपपदे सति मृङ् प्राणत्याग इति धातोः पचाद्यचि अच प्रत्यये सति तोमर् इति शब्दः सिद्धः भवति। ततः शृ हिंसायां
इति धातोः शृङ्गारभृङ्गारौ इत्यनेन सूत्रेण आरन् इति प्रत्यये सति शृङ्गार इति शब्दः सिद्धः भवति। ततः डुभ्रियधारणपोषणयोः इति धातोः शृङ्गारभृङ्गारौ इत्यनेन आरन् प्रत्यये सति भृङ्गारशब्दः सिद्धः भवति। मदिहर्षे इति धातोः अङ्गि मदि मन्दिभ्य आरन् इत्यनेन आरन् प्रत्यये सति मन्दारशब्दः सिद्धः भवति। ततः वशकान्तौ इति धातोः वशेः किच् इत्यनेन ईरन् इति प्रत्यये सति उशीर् इति शब्दः सिद्धः भवति सम्प्रसारणादिकं कृत्वा। ततः तिम आर्द्रीभावे इति धातोः किरच् इति प्रत्यये सति तिमिर् इति शब्दः सिद्धः भवति। ततः शशप्लुतगतौ इति धातोः अजिर शिशिर इत्यादि सूत्रद्वारा किरच् इति प्रत्यये सति शिशिर इति शब्दः सिद्धः भवति। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रे अत्र सूत्रमेकं पठामः। आम्, सूत्रं भवति शोपधः इति। शः उपधा यस्य सः शोपधः। सम्यक् प्रथमाविभक्तेः एकवचनान्तमिदं पदं भवति। पुमान् लिङ्गम् इति एतद्द्वयम् अत्र अनुवर्तते। अपि च तत्र रश्मेरकारान्तः इति अस्मात् सूत्रात् अकारान्तः इत्यपि अनुवर्तते। षकारान्तः यः शब्दः शोपदः यः शब्दः अकारान्तश्च सः पुल्लिङ्गे भवति इति अर्थः भवति। वृषः वृक्षः इति उदाहरणद्वयमत्र भवति। तत्र वृषुसेचन इति धातोः इहुपदज्ञापरीग्रहकः इत्यनेन कप्रत्यये सति वृषः इति प्रयोगः सिद्धः भवति। वृक्षवर्णे इति धातोः पचाद्यचि सति वृक्ष इति शब्दः सिद्धः च भवति। अस्यापवादः पठ्यते। सूत्रम् अस्ति अग्रे। शिशिरशीर्षाम्बरीषपीयूषपुरीषकिल्बिषकल्माषाणि नपुंसके। एते क्षन्तव्य शिरीष एवं खलु। शिरीष शीर्ष अम्बरी शिरीष शीर्ष शिरीष शीर्षाम्बरीषपीयूषपुरीषकिल्बिषकल्माषाणि कल्माषाणि नपुंसके एवं खलु। तर्हि शिरीष इत्यादयः ये शब्दाः अत्र पठिताः वर्तन्ते एते शोपधाः वर्तन्ते यदि तर्हि अपि एते पुल्लिङ्गतान् न भजते, नपुंसकलिङ्गे एते शब्दाः भवन्ति इति भावः। श्रुहिंसायाम् इति धातोः श्रुभ्रुभ्यां कित् इत्यनेन ईशन् इति प्रत्यये सति शिरीष इति शब्दः सिद्धः भवति। ततः अभिशब्दे इति धातोः तत्र औणादिक अम्बरीष इति सूत्रद्वारा निपातनेन अम्बरीष इति शब्दः सिद्धः भवति। ततः पीय इति धातोः तत्र पीये रूषन् इति सूत्रद्वारा ऊषन् इति प्रत्यये सति पीयूष इति शब्दः सिद्धः भवति। ततः पृपालनपूर्णयोः इति धातोः कृतृभ्याम् ईशन् इति सूत्रद्वारा ईशन् इति प्रत्यये सति पुरीष इति शब्दः सिद्धः भवति। ततः किल श्वैत्य क्रीडनयोः इति धातोः किलेर्बुक्च इति सूत्रात् टिषच् इति प्रत्यये सति तत्र किल्बिष इति शब्दः सिद्धः भवति। ततः करक्षेपे इति धातोः क्विप् प्रत्यये सति कर इति शब्दः सिद्धः भवति, कल् इति शब्दः सिद्धः भवति। ततः मषहिंसायाम् इति धातोः ण्यन्तात् पचाद्यजन्तः प्रयोगः माष इति सिद्धः भवति। कल् चासौ माषश्च कल्माष इति तत्र सिद्धं भवति। नाम वर्णविशेषस्य वर्णवाचकः शब्दविशेषः अयं भवति। सर्वस्यापि शब्दस्य प्रकृते शोपदः इत्यनेन या नपुंसकलिङ्गता प्राप्ता सा नित्यतया न भवति, परन्तु पुल्लिङ्गता अपि भवति, नपुंसकलिङ्गता अपि भवति। शोपदः इत्यनेन तु पुल्लिङ्गता भवति एवं खलु। प्रकृतसूत्रेण नपुंसकलिङ्गता अपि भवति। अत एव तत्र शिरीषः शिरीषम् इति उभयथा अपि उदाहरणानि भवन्ति। शिरीषः वृक्षविशेषो भवति। ततः अग्रिमं सूत्रं पठामः।
नैव, एतेन तु मया उभयथा उक्ता दोषः तत्तु अग्रिमसूत्रे। शिरीष इत्यादि सूत्रद्वारा तु नपुंसकलिङ्गे एव केवलं रूपं शिरीषम् इति तावदेव तत् परिष्करणीयम्। अग्रिमं सूत्रं पश्यामः। अग्रिमसूत्रद्वारा अस्ति तथा किं पुल्लिङ्गे अपि रूपाणि भवन्ति नपुंसकलिङ्गे अपि भवन्ति इति। सम्यक्। तत्र सूत्रं पठामः। यूषकरीषमिषविषवर्षाणि नपुंसके च एते शब्दाः नाम यूषकरीषमिषविषवर्ष एते शब्दाः पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति। तदेव कथयति व्याख्याता। चात् पुंसि अयं यूषः इदं यूषम् इत्यादि नाम अन्यानि अपि उदाहरणानि अत्र द्रष्टव्यानि इति। सम्यक्। तत्र यूषबन्धे इति धातोः इगुपदज्ञापीग्रहकः इत्यनेन कप्रत्ययः सति यूषशब्दः सिद्धः भवति। ततश्च कृ विक्षेपे इति धातोः क्रूद्रूभ्याम् ईशन् इत्यनेन ईशन् प्रत्ययः सति करीष इति शब्दः सिद्धः भवति। ततः मिषस्पर्धायाम् इति धातोः इगुपदज्ञापीग्रहकः इत्यनेन कप्रत्ययः सति तत्र मिषशब्दः सिद्धः भवति। ततः विषविप्रयोगे इति धातोः युगपदज्ञापीग्रहकः इत्यनेन कप्रत्ययः सति विषप्रयोगः सिद्धः भवति। ततः वर्ष इत्यत्र व्रियवर्ण इति धातोः वृतृवदि इत्यादि सूत्रद्वारा सप्रत्ययः सति षत्वादिकं कृत्वा धातोः गुणादिकं च विधाय वर्ष इति शब्दः च सिद्धः भवति। उभयत्र सर्वत्र उभयलिङ्गत्वं भवति। पुल्लिङ्गे अपि एते शब्दाः भवन्ति नपुंसकलिङ्गे अपि एते शब्दाः भवन्ति इत्यर्थः। ततः अग्रिमं सूत्रं वयं पठामः। अग्रे सूत्रं भवति सोपधः इति। सः उपधा यस्य सः सोपधः। सः नाम अत्र वर्णः विवक्षितः। तत्र पुमान् लिङ्गम् अथवा लिङ्गं पुमान् इत्येतद् अधिकारद्वयम् अनुवर्तते। ततश्च तत्र प्राग्रश्मेरकारान्तः इत्यतः अकारान्तः इत्यपि अनुवर्तते। वत्सः वायसः महानसः सर्वेपि सोपधः इति शब्दाः सन्ति। अकारान्ताश्च वर्तन्ते। वयगतौ इति धातोः वयश्चित्यनेन असच् इति प्रत्ययः सति वयस इति प्रत्ययः तस्य णिदोदभावः भवति। धातोः उपधः वृद्धिः भवति। वायस इति जायते काकार्थे। नैव वत्सः इति मया त्यक्तः आदौ शब्दः। वद् इति धातोः वृतृवद् इत्यादिगुणादिसूत्रद्वारा सप्रत्ययः सति वत्स् इति शब्दः सिद्धः भवति। चर्त्वात् दकारस्य धातोः दकारस्य तकारः भवति। वायस इत्यत्र वयधातोः असच् प्रत्ययः सति वायस इति शब्दः सिद्धः भवति। महानसः इति तु महत् अनस् इत्यनयोः द्वयोः समासद्वारा महानस इति शब्दः सिद्धः भवति। अत्र अनोष्मा यस्रसाञ्जातिसंज्ञयोः इति उणादिसूत्रद्वारा टच् प्रत्ययः च भवति। सोपधः अयमपि शब्दः वर्तते। अतः एते सर्वे शब्दाः पुल्लिङ्गे भवन्ति। अस्य अपवादः पठ्यते। अपवादः भवति एवं। पनस बिस बुस साहसानि नपुंसके। पनसादयः इति शब्दाः नपुंसकलिङ्गे भवन्ति इति। पनस्तुतौ इति धातोः अत्यविचमित इत्यादि सूत्रद्वारा असच् इति प्रत्ययः सति पनस इति शब्दः सिद्धः भवति। ततः तत्र बिस इत्यत्र बिसप्रेरण इति धातोः युगपदज्ञापीग्रहकः इत्यनेन बिस इति शब्दः सिद्धः भवति। ततः बुस उत्सर्गे इति धातोः युगपदज्ञापीग्रहकः इत्यनेन बुस इति शब्दः सिद्धः भवति कप्रत्ययः सति। सहसि बले भवम् इति अर्थे सहसा कृतम् इति वा अर्थे तत्र भवः इत्यनेन नाम सहस् इति शब्दात् तत्र भव इत्यनेन अणप्रत्ययः सति साहस् इति शब्दः च सिद्धः भवति। एते सर्वे शब्दाः नपुंसकलिङ्गे एव भवन्ति। अतः पनसं बिसं बुसं साहसम् एवं नपुंसकता एव अत्र प्रयोक्तव्या। अग्रे अत्र सूत्रमुच्यते। तत्र
चमसांसरसनिर्यासोपवासकार्पासवासभासकासकांसमांसानि नपुंसके चात् पुंसि अत्रापि अवगन्तव्यम्। एते शब्दाः चमसादयः शब्दाः पुल्लिङ्गेऽपि भवन्ति नपुंसकलिङ्गेऽपि भवन्ति। तत् कथयति तत्र मूले इदं चमसम् अयं चमसः इत्यादि। सम्यक्। तर्हि तत्र चमु अदने इति धातोः अत्यविचेत्यादि उणादिसूत्रद्वारा असच प्रत्यये सति चमस् इति शब्दः सिद्धः भवति। अंससमाघाते इति धातोः अमगत्यादिषु इति अवाधातोः अमेः सन् इत्यनेन सन् प्रत्यये सति अंसशब्दः सिद्धः भवति। रस इति रस आस्वादनधातोः ण्यन्तात् अजन्तात् अथवा ण्यन्तात् घञन्तात् रसशब्दः सिद्धः भवति। णेर्निटिति णेर्लोपः अत्र अवगन्तव्यः भवति। यथा चौरादिकः अयं धातुः। ततः निरपूर्वकात् यसु प्रयत्निति धातोः घञ् प्रत्यये सति निर्यास इति शब्दः सिद्धः भवति। ततः उपपूर्वकात् वस निवासे इति धातोः घञ् प्रत्यये सति उपवास इति शब्दः सिद्धः भवति। ततः डुक्रिय इति धातोः क्रियः पासः इति पास इति प्रत्यये सति कर्पास इति शब्दः सिद्धः भवति। ततः कर्पासेन निर्मितम् इत्यनेन इत्येतस्मिन् अर्थे औणादिके अण् प्रत्यये सति कार्पास इति शब्दः सिद्धः भवति। ततः वसनिवासे इति धातोः हलश्च इत्यनेन घञ् प्रत्यये सति वास इति शब्दः सिद्धः भवति। ततः भास इत्यत्र भसभर्सनदीप्तयोः इति धातोः भावार्थके घञ् प्रत्यये सति भास इति शब्दः सिद्धः भवति। ततः तत्र कास्रे शब्दकुत्सायाम् इति कास धातोः घञ् प्रत्यये सति कास इति शब्दः सिद्धः भवति। ततः कसि गति शासनयोः नाम तत्र इदित्वा नुं भवति। ततः घञ् प्रत्यये सति तत्र भावार्थे घञ् प्रत्यये सति कांस इति शब्दः सिद्धः भवति। तत्र वस्तुतः घञ् सति तु कंस इत्येव भवति। ततः स्वार्थे अण कश्चन वक्तव्यः भवेत्। ततः कांस इति शब्दः सिद्धः भवति। ततः मन ज्ञाने इति धातोः मनेर्दीर्घश्च इति सूत्रद्वारा सप्रत्यये सति मांस इति च शब्दः सिद्धः भवति। ततः तत्र एते एव शब्दाः अत्र भवन्ति। एते पुल्लिङ्गेऽपि नपुंसकलिङ्गेऽपि भवन्ति इति उक्तमेव। सम्यक्। इदानीम् अग्रिमं सूत्रं पश्यामः। तत्र व्याख्याता इङ्गितं करोति। पश्यन्तु। कंसं च प्राणिनी इति अस्ति खलु सूत्रं। व्याख्यायामपि मूलेऽपि दृश्यते। अतः एतावान् भागे विशेषम् अपश्यत व्याख्यात्रा एतावता न किमपि उक्तम् एवं खलु। ततः अस्य सूत्रस्य पदपरिचयमादौ प्राप्नुमः। कंसम् इति तत्र प्रथमाविभक्तेः एकवचनान्तं पदं भवति। च इति अव्ययपदं भवति। अप्राणिनी इति सप्तमीविभक्तेः एकवचनान्तं भवति। प्राणः सन्ति अस्मिन् इति प्राणी, न प्राणी इति अप्राणी, तस्मिन् अप्राणिनी। सोपधः इत्यत्र अनुवर्तते। प्राग्रश्मेर्कारान्तः इत्यतः अकारान्तः इत्यनुवर्तते। पुनः पुमान् नपुंसके लिङ्गम् एते अधिकाराः च अत्र लभ्यन्ते। नाम गतसूत्रात् नपुंसके इत्यपि अत्र आयाति। तत्र प्राण्यर्थात् भिन्नार्थे कंसशब्दः उभयलिङ्गे नाम पुल्लिङ्गे नपुंसकलिङ्गे च भवति इति। कंसो स्त्रीपानभाजनम्। प्राणिनि तु कंसो नाम कश्चिद्राजा इति। एवं खलु। तर्हि प्रकृते गतसूत्रेण किमुक्तं? नपुंसके च नाम उभयलिङ्गत्वम् उक्तम्। अत्र अर्थविषये विशेषः उच्यमानः अस्ति। व्याख्याता कथ्यते कंसमिति शब्दस्य निर्देशात् नपुंसके च इत्यस्य सम्बन्धः नाम गतसूत्रे नपुंसके च इत्युक्तं तस्य सम्बन्धः वर्तते। अप्राणिवाच्य कंसशब्दः इत्यर्थः। सम्यक्। अप्राणिवाचकः कंसशब्दः एव तत्र उभयलिङ्गित्वं प्राप्नोति। यः तु प्राणिवाचकः अस्ति सः तु पुल्लिङ्गे एव भवति। कंसः इति अत्र सूत्रेण विशेषम् उक्त्वा कंसशब्दविषयकः नियमः कृतः इति भावः। सम्यक्। ततः अग्रे अत्र सूत्रं भवति रश्मिदिवसाभिधानानि इति अस्ति।
तत्र रश्मिदिवसाभिधानानि इति प्रथमाविभक्तेः बहुवचनान्तं पदं भवति। तत्र एकमेव पदं सूत्रे भवति। रश्मिश्च दिवसश्च रश्मिदिवसौ, तयोः अभिधानानि रश्मिदिवसाभिधानानि। द्वन्द्वगर्भ इतरेतरयोगद्वन्द्वगर्भ षष्ठीतत्पुरुषः अत्र भवति। पुमान् लिङ्गम् इत्येतद् अधिकारद्वयञ्च अत्र सम्बध्यते। तर्हि रश्मिवाचकाः ये शब्दाः वर्तन्ते, दिवसवाचकाः च ये शब्दाः वर्तन्ते, ते पुल्लिङ्गे भवन्ति इति सूत्रस्य अर्थः। एतानि पुंसि स्युः इति उक्तमेव। रश्मिर्मयूखः, दिवसो घस्रः इति। रश्मिवाचकशब्दः मयूखः भवति। एवं खलु खलु तत्र माङ् मान इति धातोः मान् ऊखो मय च इति उणादिसूत्रद्वारा ऊख इति प्रत्ययः भवति। धातोः मै इति च आदेशः भवति। मयूः इति शब्दः सिद्धः भवति। प्रकृतसूत्रेण पुल्लिङ्गता विधीयते। दिवसो घस्रः इति भवति। एवं खलु तर्हि तत्र घस्ल अदने इति धातोः स्फायितञ्च इत्यादि उणादिसूत्रद्वारा रक् प्रत्ययः सति घस्र इति शब्दः सिद्धः भवति। पुल्लिङ्गता च अत्र भवति। दिवसशब्दः रश्मिशब्दश्च तु अत्र अन्तर्भवत्येव, नाम पुल्लिङ्गे भवत्येव इति भावः। अग्रे सूत्रम् उच्यते दधीति स्त्रियाम् इत्यस्ति। क्षन्तव्यः, दीधिति स्त्रियाम् पूर्वस्यापवादः। किरणवाचकः शब्दः वर्तते दीधितिः, नाम रश्मिवाचकः शब्दः वर्तते। तथापि अत्र पूर्वसूत्रद्वारा पुल्लिङ्गता न भवति, परन्तु स्त्रीलिङ्गता एव भवति। सम्यक्। दीधिं दीप्तिरेव नयोः इति धातोः क्तिचिक्तौ च संज्ञायाम् इत्यनेन सूत्रेण क्तिच प्रत्यये सति दीधितिः इति शब्दः सिद्धः भवति। सम्यक्। अग्रे सूत्रं भवति। व्याख्याता च इङ्गितं करोति सूत्रं प्रति। दिनाहनि दिवसाभिधानौ इमौ इति मूले सूत्रं द्रष्टव्यं। दिनाहनि नपुंसके। दिनाहनि इति प्रथमाविभक्तेः द्विवचनान्तं भवति। नपुंसके इति सप्तमीविभक्तेः एकवचनान्तं भवति। दिनञ्च अहश्च। दिनाहनि इति प्रथमाविभक्तेः द्विवचनान्तम् उक्तमेव। नपुंसके इति सप्तम्यन्तम् उक्तं। लिङ्गम् इति अनुवर्तते। दिन इति अहन् इति च शब्दः दिवसवाचकः अस्ति चेदपि पुल्लिङ्गे न भवति, नपुंसकलिङ्गे भवति। रश्मि दिवसाभिधानानि इत्यस्य अपवादः अयं भवति। सम्यक्। दीङ्क्षय इति धातोः इण् सिञ्चि इत्यादि उणादिसूत्रद्वारा नकप्रत्यये सति तत्र दिन इति शब्दः सिद्धः भवति। बाहुलकात् धातोः ह्रस्वः जायते। अहन् इत्यत्र ओहाक्त्याग् इति धातोः नञ्जहातेः इत्यनेन कनि प्रत्यये सति नै उपपदे तत्र हा धातोः कनिन् इति प्रत्यये सति अहन् इति शब्दः सिद्धः भवति। नलोपोनयः इत्यनेन नलोपादिकमत्र द्रष्टव्यं भवति। अहन् इति अत्र सिद्ध्यति। अयमप्यपवादः इत्युक्तं कस्य? रश्मिदिवसाभिधानानि इत्येतस्य। दिवसाभिधानौ इमौ इति तद् उक्तमेव। अग्रे मानाभिधानि इति उच्यते। मानस्य अभिधानानि मानाभिधानानि षष्ठी तत्पुरुष षष्ठीविभक्तेः बहुवचनान्तम् अत्र भवति इदं पदं। तत्र पुमान् लिङ्गम् इत्येतद्वयमनुवर्तते। मानाभिधानानि नाम मान वाचकानि शब्दस्वरूपाणि पुल्लिङ्गे भवन्ति इति। नाम मानम् अत्र मापविशेषः परिमापविशेषः विवक्षितः वर्तते। एवं खलु। कुडवः प्रस्थः इति उदाहरणद्वयम् अत्र उच्यते। कुडिदाः इति धातोः बाहुलकात् औणादिके कवच इति प्रत्यये सति कुडव इति शब्दः सिद्धः भवति। ततः प्रस्थ इति प्रपूर्वकात् ष्ठागतिनिवृत्त इति धातोः गञर्थकविधानमिति कप्रत्यये सति प्रस्थ इति शब्दः सिद्धः भवति। प्रकृतसूत्रेण उभयोः पुल्लिङ्गता
भवति इति। ततः अग्रिमं सूत्रं पश्यामः। द्रोणाढकौ नपुंसके च इति। द्रोणाढकौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति, नपुंसके इति सप्तम्यन्तं भवति, च इति अव्ययं भवति। सम्यक्। तत्र द्रोणश्च आढकश्च द्रोणाढकौ इति एवं विग्रहः भवति। पुमान् लिङ्गम् इति च अनुवर्तते। तत्र नाम परिमापनवाचकौ सन्तावपि एतौ शब्दौ द्रोण अपि च आढक इति एतौ शब्दौ नपुंसके च नपुंसकलिङ्गे अपि भवतः, पुंलिङ्गे तु भवतः एव, नपुंसकलिङ्गे अपि भवतः। इदं द्रोणम्, अयं द्रोणः, इदमाढकम्, अयमाढकः इति एवं अत्र लिङ्गव्यवस्था ज्ञेया। द्रोण इत्यत्र द्रुगतौ इति धातोः कृ इति ऊणादिसूत्रद्वारा न प्रत्यये सति सिद्धिः भवति। आङ्पूर्वकात् ढौकृगतौ इति धातोः प्रशोदरादित्वात् नाम पचाद्यचि प्रशोदरादित्वात् च आढक् इति शब्दः सिद्धः भवति। सम्यक् उभयलिङ्गत्वम् अत्र भवति इति अत्र अवगन्तव्यं। सम्यक्। ततः अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। खारीमानिके मूले पश्यामश्चेत् सूत्रं भवति खारीमानिके स्त्रियां। खारीमानिके इति प्रथमाविभक्तेः द्विवचनान्तं पदं भवति, स्त्रियाम् इति सप्तमीविभक्तेः एकवचनान्तं भवति। खारी च मानिका च खारीमानिके। सम्यक्। स्त्रियाम् इति सप्तम्यन्तम् इत्युक्तमेव लिङ्गम् इति अत्र सम्बध्यते। ततः खारी इति शब्दः मानिका इति च शब्दः सः स्त्रीलिङ्गे भवति, परिमाणवाचकः अस्ति यदि तर्हि अपि। सम्यक् इति अस्ति। खम् आरात् इति विग्रहे खम् पूर्वकत्वात् खम् उपपदात् खम उपपदे सति आङ् पूर्वकात् रा धातोः मूलविभुजादिभ्यः कः इत्यनेन कः प्रत्ययः सति खारी नाम खार् इति सिद्ध्यति। ततः षिद्गौरादिभ्यश्चित्यनेन ङीषि सति खारी इति शब्दः सिद्धः भवति। ततः मन ज्ञाने इति धातोः हेतुमण्यन्तात् णुल् प्रत्ययः भवति। ततः अकादेशः टापि च सति इत्यादिकं च कृत्वा मानिका इति प्रयोगः सिद्धः भवति। प्रकृतसूत्रेण तत्र स्त्रीलिङ्गता भवति। इयं खारी, इयं मानिका। सम्यक्। व्याख्याता किं कथयति? मानाभिधानत्वात् पुंस्त्वे प्राप्ते अयमारम्भः इति। सम्यक्। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। कथयति बहुत्वञ्चेति। मूले पश्यामश्चेत् दाराक्षतलाजासूनां बहुत्वञ्च इत्यस्ति। दाराक्षतलाजासूनाम् इति षष्ठीविभक्ते बहुवचनान्तं पदं भवति। बहुत्वम् इति प्रथमविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। दार, अक्षत, लाजा, असु एतेषामत्र इतरेतरयोगद्वन्द्वः भवति। सम्यक्। ततः बहुत्वञ्च बहुवचनत्वञ्च भवति। चकारः पुंस्त्वस्य समुच्चायकः इति उच्यते व्याख्यात्रा। सम्यक्। तर्हि इमे दाराः पत्न्यर्थे उच्यते अयं शब्दः। तत्र बोध्यते काचित् नाम बोधः कस्याश्चित् एकस्याः भवति, परन्तु नित्यबहुवचनान्तः शब्दः इमे दाराः इत्येव प्रयुज्यते। द्रुवदारण इति धातोः दारजारौ कर्तृनिलुक्च इत्यतः घञ् प्रत्ययः भवति। निलोपादिकं कृत्वा ण्यन्तः यन् धातुः भवति, दारशब्दः सिद्धः भवति। अक्षत इत्यत्र तु क्षिणुहिंसायाम् इति धातोः नपुंसके भावव्यक्तः इत्यनेन प्रत्ययः भवति। क्षत इति सिद्ध्यति। अनुनासिकलोपः अपि अत्र अवगन्तव्यः। न क्षतम् अक्षतम् अथवा अविद्यमानं क्षतं येषान्ते अक्षताः। लजभर्जने इति धातोः अकर्तृचकारके संज्ञायाम् इति सूत्रद्वारा घञ् प्रत्ययः सति लाज इति शब्दः सिद्धः भवति। बहुवचन नित्यबहुवचनान्ततः भवति लाजाः।
असुक्षेपणे इति धातोः अथवा असुदीप्तौ इति धातोः शृ स्पृस्नि इत्यादि सूत्रद्वारा उप्रत्यय सति असुशब्दः सिद्धः भवति। दाराक्षलताजासूनां बहुत्वञ्च सर्वत्र एतेन सूत्रेण अत्र स्त्रीलिङ्गता नित्यबहुवचनान्तता च अवगन्तव्या। नित्यस्त्रीलिङ्गता च अपि भवति। दाराः अक्षताः लाजाः असवः इति। ततः अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। नाड्यपजनोपपदानि व्रणाङ्गपदानि समग्रं सूत्रमेव पठितवान् अस्ति। तत्र नाड्यपजनोपपदानि व्रणाङ्गपदानि एवं भवति सूत्रम्। सूत्रे द्वे पदे स्तः। नाड्यपजनोपपदानि इति प्रथमाविभक्तेः बहुवचनान्तं भवति। व्रणाङ्गपदानि इत्यपि प्रथमाविभक्तेः बहुवचनान्तमेव भवति। समीचीनं। तर्हि तत्र अस्य सूत्रस्य विग्रहं पश्यामः। नाडी च अपश्च जनश्च नाड्यपजनाः ते नाड्यपजनाः उपपदं येषां तानि नाड्यपजनोपपदानि सम्यक् प्रथमाविभक्ते बहुवचनान्तमिदं भवति। व्रणाङ्गपदानि व्रणञ्च अङ्गञ्च पदञ्च व्रणाङ्गपदानि सम्यक् पुमान् इति अनुवर्तते लिङ्गम् इति च अनुवर्तते। प्रकृते यथासङ्ख्यनियमः प्रवर्तते। सम्यक् मूले सूत्रार्थः कृतः वर्तते द्रष्टव्यं। यथासङ्ख्यं नाड्याद्युपपदानि व्रणादीनि पुंसि स्युः इति खलु। नाम नाडी इति उपपदं चेत् ततः परतः व्रण इति अपेक्षितः शब्दः। एवम् अप अङ्ग जनपद इति त्रयाणां यथासङ्ख्यसम्बन्धः वर्तते। व्याख्याता किं कथयति? अत्र उपपदशब्दः पूर्वपदपरः न तु तत्रोपपदं सप्तमीस्थमिति तत्संज्ञकपरः तस्य प्राप्त्यभावात् इति। एवं खलु। पूर्वपदपरः एव उपपदशब्दः प्रकृते वर्तते। तत्रोपपदं सप्तमीस्थम् इति नास्ति इति भावः। तर्हि उदाहरणानि पश्यन्तु। नाडीव्रण अयं नाडीव्रणः अयम् अपाङ्गः अयं जनपदः सम्यक् इत्यस्ति। तत्र तदेव नाड्याः व्रणः अपपूर्वात् अङ्ग इति चेत् अपाङ्गः जनपदः इति शब्दाः भवन्ति खलु। श्रुतपूर्वाः शब्दाः सर्वेषां पुल्लिङ्गता प्रकृतसूत्रेण भवति तावदेव। एवं खलु। प्रकृतसूत्रेण पुल्लिङ्गे एते शब्दाः भवन्ति। ततः अग्रे काचित् पङ्क्तिः अस्ति। अत्र व्रणादीनाम् उभयलिङ्गत्वेपि क्लीवत्व अनुवृत्त्यर्थं सूत्रम्। अत्र मूले कश्चन दोषः अस्ति मम पुस्तके। क्लीबत्वानुवृत्ति इति नास्ति, क्लीबत्वनि इति अस्ति। तत्र अवधानं कर्तव्यं। नि इति क्लीबत्वनिवृत्त्यर्थं सः दोषः जातः वर्तते। किमुक्तं? व्रणादीनाम् उभयलिङ्गत्वे अपि एवं खलु। तत्र कार्षापणस्वर्णसुवर्णवर्णव्रण इत्यत्र व्रणादयः पठितः खलु। तेषाम् उभयलिङ्गत्वं विहितं वर्तते। क्लीबत्वनिवृत्त्यर्थं तत्र उभयलिङ्गत्वे तत्र नपुंसकलिङ्गोपि लिङ्गमपि एकं वर्तते। तत्र नपुंसकलिङ्गस्य निवृत्तिः भवतु पुल्लिङ्गता एव भवतु तदर्थमिदं सूत्रं वर्तते। तदेव व्याख्याता कथयति। नपुंसकाधिकारे मुखनयन इत्यादि वक्ष्यमाणसूत्रेण विवराभिधानत्वेन क्लीबत्वं प्राप्तं तन्निवृत्त्यर्थमित्यर्थः। अग्रेपि एकं सूत्रं वर्तते। तेन अत्र प्राप्तिः भवति अन्येषु शब्देषु व्रणेतरशब्देषु एवं खलु। तस्य निवृत्तिः भवतु तदर्थम् इदं सूत्रं वर्तते इति अत्र एतेन उच्यते इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अद्यतनपाठः अत्रैव उपसंहरामः। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। एवञ्च प्रकृते
लिङ्गानुशासनप्रकरणस्य क्षन्तव्यः आदौ मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च लिङ्गानुशासनप्रकरणस्य अस्य षष्ठ एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। अवान्तरप्रकरणस्य पुल्लिङ्गाधिकारप्रकरणस्य तु अयं चतुर्थः पाठः च सम्पन्नः जातः। नमः सर्वेभ्यः श्रोतृभ्यः। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थितः भवामः।